नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। लोकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। इदानीं सद्यः चतुर्थाध्यायः चलति। तत्र चतुर्थाध्याये प्रथमपादे अधिकरणत्रयं समाप्तं खलु। अधिकरणत्रयं समाप्तम् इति मन्ये। तत्र तत्र प्रथमे अधिकरणे श्रवणादीनाम् आवृत्तिः अस्ति इति निर्धारितं वर्तते। ब्रह्मविषयक श्रवणमनननिदिध्यासनानाम् आवृत्त्यैव अनुष्ठानं कर्तव्यं, सकृदनुष्ठानेन फलं न भवति दृष्टफलत्वात् इति तत्र निर्णयः कृतः। तदनन्तरं द्वितीये अधिकरणे ब्रह्मविषयकश्रवणादीनाम् आवृत्तिः तत्र विचारिता खलु। अतः श्रवणादीनां विषयभूतं यद् ब्रह्म तद्ब्रह्म आत्मत्वेन ग्राह्यं वा अथवा आत्मभिन्नत्वेन ग्राह्यं वा इत्यादि विचारः तत्र कृतः। तत्र आत्मेति तु उपगच्छन्ति ग्राहयन्ति च इति सूत्रेण श्रुतिप्रामाण्यात् आत्मत्वेनैव ब्रह्मग्राह्यम् इति निरूपितं तत्र। तदनन्तरं तृतीये अधिकरणे यथा ब्रह्मणः आत्मत्वेन उपासनं तद्वत् इतरेषां प्रतीकादीनामपि नाम मनः आदिप्रतीकानामपि आत्मत्वेनैव ग्रहणं भवति। मनोब्रह्मेत्युपासीत इत्यत्र मनसः यत्र उपासनं क्रियते तत्र मनसः अपि आत्मत्वेन उपासनं भवतु, आत्मभिन्नत्वेन मास्तु इति शङ्कायां तथा नास्ति। न प्रतीके न हि सः, प्रतीकम् आत्मत्वेन उपासकः न गृह्णाति, आत्मभिन्नत्वेनैव प्रतीकोपासना कर्तव्या इति तत्र निर्धारितं वर्तते। भवतु। एवञ्च अधिकरणत्रये अयं विषयः समाप्तः। इदानीं चतुर्थम् अधिकरणम् आरभ्यते, ब्रह्मदृष्ट्यधिकरणम् इति। ब्रह्मदृष्टिरुत्कर्षात् इति अत्र सूत्रम्। भवतु। अत्र एवं संशयः अस्ति, प्रतीकोपासनेषु संशयः। ब्रह्मज्ञाने निर्गुणोपासने वा तादृश उपासनेषु ब्रह्मज्ञाने वा निर्गुण उपासनायां वा न संशयः, अपि तु यत्र प्रतीकोपासना ब्रह्मणः विषये प्रतीकोपासना विधीयते तत्र संशयः। नाम मनोब्रह्मेत्युपासीत इत्युपासनम् अस्ति। तत्र मनः इति प्रतीकं, तत्र प्रतीके ब्रह्मणः उपासनम्। एवं विज्ञानं ब्रह्म चेद्वेद इति, नाम ब्रह्मेत्युपासीत इति बहुत्र तत्तत् प्रतीकेषु ब्रह्मणः उपासनं विधीयते। तत्र अयं विचारः क्रियते, प्रतीके ब्रह्मदृष्टिः कर्तव्या वा, ब्रह्मणि प्रतीकदृष्टिः कर्तव्या वा इति संशयः। भेदः कः आगच्छति इति किञ्चित् प्रथमतः परिशीलयामः। इदानीं पश्यतु, सालग्रामे विष्णुबुद्धिः इत्युक्तौ तत्र मुख्यत्वं कस्य आगच्छति? सालग्रामस्य आगच्छति। नाम सालग्रामस्यैव पूजा क्रियते, अक्षता समर्पणादिकं सर्वं कस्य क्रियते? सालग्रामस्यैव क्रियते खलु। सालग्रामस्य मुख्यत्वं
तत्र विष्णुबुद्धिः आरोप्यते। सालग्राममेव अर्चयति, तत्र विष्णुबुद्धेः आरोपमात्रम्। एवं प्रकृते ब्रह्मणः मुख्यत्वं तत्र मन आदीनां दृष्टिः इति वा, अथवा मन आदीनामेव मुख्यत्वं तत्र ब्रह्मदृष्टिर्वा इति संशयः। अत्र एवमेव आगच्छति झटिति बुद्धौ, ब्रह्मणः एव खलु मुख्यत्वं वक्तव्यम्, अतः ब्रह्मणः एव मुख्यत्वेन उपासनं, तत्र मन आदीनां दृष्ट्यारोपः इति सद्यः बुद्धौ स्फुरति साधारणानां। किन्तु तथा नास्ति। यद्यपि प्रतीकोपासनेषु प्रतीकस्यैव मुख्यत्वं, तथापि उत्कृष्टस्य ब्रह्मणः एव मन आदिषु आरोपः कर्तव्यः। नाम मन आदीनामेव मुख्यत्वं प्रतीकत्वात् तत्र उत्कृष्टस्य ब्रह्मणः दृष्टिः आरोपणीया। एवञ्च ब्रह्मदृष्ट्या मन आदीनामेव उपासनम् इति अत्र सिद्धान्तः क्रियते। भवतु अयम् अत्र सारः। इदानीं पङ्क्तिशः तस्य अर्थम् इदानीं गृह्णन्। ब्रह्मदृष्टिरुत्कर्षादिति सूत्रं सिद्धान्तसूत्रमेव अस्ति। तेष्वेव उदाहरणेषु अन्यः संशयः। तेष्वेव उदाहरणेषु इत्युक्तौ पूर्वाधिकरणोक्तसंशयेषु। मनोब्रह्मेत्युपासीत इति वाक्यं पूर्वमुक्तं खलु। मनोब्रह्मेत्युपासीत, नामब्रह्मेत्युपासीत इत्यादिषु संशयः। नाम विषयवाक्यं पूर्वस्मादधिकरणादेव ग्राह्यम् इति। किम् आदित्यादयः ब्रह्मणि अध्यसितव्याः, किं वा ब्रह्मदृष्टिः आदित्यादिषु इति। तत्र आदित्यः, आदित्यो ब्रह्मेत्यादेशः इति वर्तते खलु। तत्र आदित्ये ब्रह्मदृष्टिः कर्तव्या वा, ब्रह्मणि आदित्यदृष्टिः कर्तव्या वा इति संशयः। कुतः संशयः? सामानाधिकरण्ये कारण अनवधारणात्। इदानीं तत्र संशयः कुतः आगतः इति वक्तव्यं खलु। इदानीं विचारः कर्तव्यश्चेत् विचारार्थं पूर्वं संशीतिः अपेक्षते। संशयस्य कारणं किम् इत्युक्तौ तत्र वाक्ये सामानाधिकरण्यं श्रूयते। आदित्यः ब्रह्म इति। आदित्यः ब्रह्म इत्युभयं प्रथमाविभक्तावेव श्रूयते। सामानाधिकरण्यग्रहे सति तत्र पूर्वमेव आगतं तृतीयाध्याये सामानाधिकरण्ये सति अर्थचतुष्टयं भाति। तत्र अर्थचतुष्टये सद्यः आरोपः इति। आरोपः नाम एकत्र अन्यदृष्टेः अन्यदृष्टिकरणम् इति। नाम भेददृष्टिः यद्यपि वर्तते, तथापि बलात् भेददृष्टेः तत्र अभेददृष्टिः आरोप्यते। भेददृष्टौ विद्यमानायामेव अभेददृष्टिः आरोप्यते। भवतु एवं रीत्या सामानाधिकरण्यम् अवगतं। तदेव पश्यतु। अत्र हि ब्रह्मशब्दस्य आदित्यादिशब्दैः सामानाधिकरण्यम् उपलभ्यते। सामानाधिकरण्यं नाम समानविभक्तिकत्वम् इत्यादि। सामानाधिकरण्यम् उपलभ्यते। आदित्यो ब्रह्म, प्राणो ब्रह्म, विद्युद् ब्रह्म इत्यादि समानविभक्तिनिर्देशात् सामानाधिकरण्यम् उपलभ्यते। सम्यक्। न च अत्र आञ्जसं सामानाधिकरण्यम् अवकल्पते। अर्थान्तरवचनत्वात् ब्रह्मादित्यशब्दानाम् इति। अत्र आञ्जसम् इत्युक्तौ नीलमुत्पलम् इति वदन्ति खलु। नीलमुत्पलं, शुक्लो घटः इत्यादिषु सामानाधिकरण्यं प्रसिद्धं। तत्र शुक्लः घटः इत्यत्र शुक्लशब्देन शुक्लगुणविशिष्टः, घटशब्देन घटः एवञ्च शुक्लगुणविशिष्टाभिन्नः घटः इति नैयायिकाः अर्थं वर्णयन्ति। तथा यदि अन्वयस्वीकारः क्रियते, प्रकृते सः अन्वयः न घटते। यतः मनः इत्युक्तौ अन्यः पदार्थः, ब्रह्म इत्युक्तौ अन्यः पदार्थः। एवञ्च भिन्नयोः पदार्थयोः अत्र पदद्वयेन उपस्थापनं क्रियते। अतः नीलमुत्पलम् इति वद्वा, शुक्लो घटः इति वद्वा अत्र सामानाधिकरण्यं न घटते। तदेव अत्र आञ्जसं सामानाधिकरण्यं नाम मुख्यं सामानाधिकरण्यं यल्लोके दृश्यते तन्न घटते इति वर्णयन्ति आचार्याः। न च अत्र आञ्जसं सामानाधिकरण्यम् अवकल्पते। अर्थान्तरवचनत्वात् ब्रह्मादित्यशब्दानाम्
अर्थान्तरं नाम भिन्नार्थकत्वम् अर्थान्तरवचनत्वात् ब्रह्मादित्यशब्दः। अत्र मध्ये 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 सन्देहाः आगच्छन्ति चेत् प्रष्टुं शक्यते। नाम कश्चन पदस्य अर्थः नावगम्यते चेत् प्रष्टुं शक्यते, चिन्ता नास्ति। भवतु। अर्थान्तरवचनत्वात् ब्रह्मादित्यशब्दानां न हि भवति गौरश्वः इति सामानाधिकरण्यं खलु। इदानीं गौः अश्वः इत्युक्तं। नीलमुत्पलम् इत्यत्र कीदृशं सामानाधिकरण्यम् अवगम्यते, तादृशं सामानाधिकरण्यं गौः अश्वः इत्यत्र तु न सम्भवति खलु। यद्यपि अत्र समानविभक्तिकत्वं वर्तते नीलमुत्पलम् इत्यत्र इव, किन्तु तथा सामानाधिकरण्यम् अत्र वक्तुं न शक्यते भिन्नार्थकत्वात्। अर्थान्तरवचनत्वात् इत्युक्तं खलु, तद्वदेव। न हि भवति गौरश्वः इति सामानाधिकरण्यं ननु प्रकृतिविकारभावात् ब्रह्मादित्यादीनां मृच्छरावादिवत् सामानाधिकरण्यं स्यात् नेत्युच्यते। भवतु अत्र मध्ये कश्चन पृच्छति। इदानीं मृद्घटः इति प्रयोगः वर्तते। मृत् नाम साधारण मृत्तिका, घटः इत्युक्तौ मृदः विकारः। इदानीं पश्यतु, तत्र मृत्पदस्य अर्थः अन्यः, घटपदार्थश्च अन्यः। तथापि मृद्घटः इति सामानाधिकरण्यं लोके दृश्यते खलु। कुतः दृश्यते इत्युक्तौ प्रकृतिविकारभावः वर्तते। मृत् प्रकृतिः, तस्य विकारश्च घटः इति। एवं प्रकृतिविकारभावः प्रकृते वर्तते। इदानीं ब्रह्म नाम प्रकृतिः, तस्य विकारः आदित्यादयः इति प्रकृतिविकारभावः वर्तते। अतः मृद्घटः इतिवत् सामानाधिकरण्यं भवतु इति शङ्कायां ननु प्रकृतिविकारभावात् ब्रह्मादित्यादीनां मृच्छरावादिवत् सामानाधिकरण्यं स्यात् नेत्युच्यते। विकारप्रविलयोः एवं प्रकृतिसामानाधिकरण्यात् स्यात् ततश्च प्रतीकाभावप्रसङ्गम् अवोचाम। भवतु। तत्र मृद्घटः इत्यत्र क्लेशो नास्ति। तत्र प्रकृतिविकारभाव अवगमेन तथा क्लेशो नास्ति। किन्तु सद्यः यदि ब्रह्मतत्त्वम् अवगतं तदा सर्वं खल्विदं ब्रह्म इतिवत् सामानाधिकरण्यम् अवकल्प्यते। नाम अग्रे आगमिष्यति, नाम सिद्धान्तलेशसङ्ग्रहेऽपि आगतं, यत्र सर्वं खल्विदं ब्रह्म इति ब्रह्मणः जगतश्च सामानाधिकरण्यम् अवगम्यते। तत्र इतरबाधः वक्तव्यः। नाम सर्वं ब्रह्म कथं भवति? इदानीं पर्यङ्कः वर्तते, घटः वर्तते, तत्सर्वं विकारजातं ब्रह्म कथं भवितुमर्हति इत्युक्तौ तत् वास्तवं नास्ति। यथा पूर्वं मया दृष्टः सर्पः रज्जुरेव, नाम सर्पो नास्ति तत्र, दृष्टस्तु सर्पः रज्जुरेव इतिवत् बाधायां, नाम सर्पस्य बाधायां तत्र सामानाधिकरण्यं यथा वर्तते तद्वत् यत् सर्वमिति एतावत् पर्यन्तं दृष्टं तद् वस्तुतः नास्ति। ब्रह्मैव इदं सर्वं दृश्यते, इदं सर्वं ब्रह्मैव दृश्यते, ब्रह्मातिरिक्तम् इदं सर्वं नास्ति इति इतरबाधायामेव तत् सामानाधिकरण्यम् अवकल्प्यते। मृद्घटः इतिवत् सामानाधिकरण्यम् अत्र न सम्भवति। अत्र तु सर्पोऽयं रज्जुः इतिवदेव सामानाधिकरण्यं वक्तव्यम्। यदि तादृशं सामानाधिकरण्यम् आदित्यो ब्रह्म इत्यत्र स्वीक्रियते तर्हि आदित्यः इत्येव नास्ति, सर्वं ब्रह्मैव इति अद्वैतबुद्धिरागच्छति। अद्वैतबुद्धौ उपासनं कर्तुं न शक्यते। ब्रह्मणि आदित्यदृष्टिर्वा आदित्ये ब्रह्मदृष्टिर्वा न सम्भवति खलु। अतः एतादृशं सामानाधिकरण्यं प्रकृतिविकारभावमादाय सामानाधिकरण्यम् अत्र वक्तुं न शक्यते। यतः मृद्घटयोरिव अत्र प्रकृतिविकारभावो नास्ति। रज्जुसर्पयोरिव रज्जुसर्पयोः यादृशः प्रकृतिविकृतिभावः तादृशः एव प्रकृतिविकृतिभावः ब्रह्मप्रपञ्चयोर्वर्तते। सम्यक्। अतः तादृशं सामानाधिकरण्यम् अत्र न सम्भवति। विकारप्रविलयोः एवं प्रकृतिसामानाधिकरण्यात् स्यात्। प्रकृतिसामानाधिकरण्यं यदि उच्यते सर्वं खल्विदं ब्रह्म इतिवत्, तर्हि विकारप्रविलयः, विकारस्य प्रविलयः ब्रह्मणि लयः एव स्यात्।
ततश्च प्रतीकाभावप्रसङ्गम् अवोचाम। प्रतीकः एव न भवति, प्रतीकाभावे तत्र उपासनमपि कर्तुं न शक्यते। परमात्मवाक्यं चेदं तदानीं स्यात्। ततश्च उपासनाधिकारः बाध्येत। परिमित विकारोपादानं च व्यर्थम्। किञ्च अत्र मुख्यः अयं विषयः वर्तते। यदि मृद्घटः इव सामानाधिकरणं यदि वक्तव्यं भवति, इदानीं सर्पोऽयं रज्जुः इतिवत् मास्तु, मृद्घटः इत्येव स्वीक्रियताम्। तथापि परिमित विकारोपादानं व्यर्थं, सर्वं ब्रह्म इति वक्तव्यं। तत्र प्रपञ्चे एकदेशम् आदित्यमादाय आदित्यो ब्रह्म इति वक्तव्यम् इति तु अपेक्षा नास्ति खलु। इदानीं सर्वमपि यदि ब्रह्म, तर्हि केवलम् आदित्यमेव आदाय आदित्यो ब्रह्म इति उक्तौ प्रयोजनं किमस्ति? किमपि प्रयोजनं नास्ति। किञ्च यदि अत्र तादृश बोधः, तादृश उपदेशः यदि अभिप्रेतः, तर्हि अत्र किं भवति? ब्रह्मस्वरूप उपन्यासः एव भवति। नाम ब्रह्मवाक्यं भवति खलु, ब्रह्मस्वरूप उपदेशः, ब्रह्मस्वरूपोपदेश स्वरूपं वाक्यं भवति, न तु उपासनापरमिदं वाक्यं भवति। ब्रह्मस्वरूपबोधनपरमेव इदं वाक्यं स्यात्। तथा सति उपासनाधिकारः भज्यते। अवगतम्? अतः उपासनाधिकारभङ्गात् परिमितविकारोपादान भङ्गाच्च अत्र तादृशं वाक्यम् इति न स्वीकार्यम्। अवगतम्? अवगतं खलु? अत्र सन्देहाः न सन्ति खलु? सन्देहः वर्तते चेत् पृच्छतु, चिन्ता नास्ति। पृच्छतु। हलो, न श्रूयते, एकवारं पुनः पृच्छतु। परिमित विकारोपादानम् इत्युक्तं खलु, तत् किम् इति खलु प्रश्नः? इदानीं विकारः इत्युक्तौ ब्रह्मणः जायमानः सर्वं, नाम इदानीं ब्रह्मणः यद्यद् जायते, ब्रह्मणः सकाशात् यद्यद् जायते तत्सर्वमपि ब्रह्मणः विकारः। ब्रह्मणः विकारः सर्वोऽपि प्रपञ्चः। यदि मृद्घटः इति वक्तव्यं, तर्हि सर्वं खल्विदं ब्रह्म इति वक्तव्यं। किन्तु अत्र उपासनावाक्ये कीदृशम् अस्ति वाक्यम्? आदित्यो ब्रह्म इति वर्तते। नाम विकारेषु एकदेशं परिमितम् एकं वस्तु आदाय, आदित्यमिति एकं वस्तु आदाय आदित्यो ब्रह्म इति उपदेशः क्रियते। तथा कुतः सर्वं ब्रह्म चेत् सर्वं ब्रह्म इत्येव वक्तव्यं। केवलम् आदित्यमात्रम् आदाय आदित्यो ब्रह्म इति कुतः वक्तव्यम्? अवगतम्? अत्र अभिप्रायः अवगतः? परिमितस्य केवलस्य एकस्य आदाय अत्र आदित्यो ब्रह्म इत्युपदेशः न भवेत्, सर्वं ब्रह्म इत्येव भवेत्। किञ्च इदम् उपासनापरं वाक्यं वर्तते, न तु ब्रह्मस्वरूपबोधनपरं वाक्यम्। भवतु, अग्रे गच्छामः। ततश्च उपासनाधिकारो बाध्येत, परिमितविकारोपादानं च व्यर्थं। तस्मात् ब्रह्मणः अग्निर्वैश्वानरः इत्यादिवत् अन्यत्र अन्यदृष्टिः अध्यासे सति क्व किं दृष्टिः अध्यस्यताम् इति संशयः। इदानीं अग्निर्वैश्वानरः इत्यत्र अग्नौ वैश्वानरदृष्टेः अध्यारोपः अथवा इदं स्वीक्रियताम्। सालग्रामो विष्णुः इति वर्तते स्मृतिवाक्यं। सालग्रामो विष्णुः इत्यत्र सालग्रामस्य विष्णोश्च प्रसिद्धं सामानाधिकरण्यं नोच्यते, प्रकृतिविकारभावो वा नोच्यते। तर्हि किम्? सालग्रामे विष्णुदृष्टेः अध्यासः इत्येव खलु तत्र अभिप्रायः। तद्वत् प्रकृतेऽपि आदित्यो ब्रह्म इत्यत्र एकत्र अन्यदृष्टेः अध्यासः इत्येव वक्तव्यम् आगतम्। एवं सति कुत्र कस्य दृष्टेः अध्यासः?
इति शङ्का भवति। ब्रह्मणि आदित्यदृष्टिर्वा आदित्ये ब्रह्मदृष्टिर्वा इति शङ्कायां तत्र एवं समाधानम् अग्रे कर्तव्यं, विचारः कर्तव्यः। प्रथमतः सन्देहः आगतः, सन्देहे सति इदानीं विचारः क्रियते। बाध्यते भवतु। संशयः इति संशयः जातः। तत्र अनियमः नियमकारिणः शास्त्रस्य अभावात् इत्येवं प्राप्तम्, अथवा आदित्यदृष्टयः एव ब्रह्मणि कर्तव्याः इत्येवं प्राप्तम्। भवतु। प्रथमतः इदं पश्यामः। अत्र पूर्वपक्षिभिः प्रथमतः इदम् उच्यते अनियमः इति। इदानीं कदाचित् गुरुः आगत्य एवं वदति, किञ्चित् कालं क्रीडतु अनन्तरं पठतु इति। एवम् अनन्तरम् इत्यपि मास्तु, किञ्चित् कालं क्रीडतु किञ्चित् कालं पठतु। इदानीं प्रथमतः क्रीडा तदनन्तरं पठनं वा, अथवा प्रथमतः पठनं तदनन्तरं क्रीडा वा इत्यत्र नियमः कोऽपि न कृतः गुरुणा। अतः स्वेच्छया प्रथमतः क्रीडां कृत्वा तदनन्तरं प्रथमतः क्रीडित्वा तदनन्तरम् अध्ययनं क्रियते, अथवा प्रथमतः एव अध्ययनं कृत्वा तदनन्तरं क्रीड्यते खलु। एवं स्वेच्छया क्रियते खलु। यत्र नियमकारणं किमपि न दृश्यते तत्र स्वेच्छया यत्किमपि स्वीकर्तुं शक्यते। एवञ्च प्रकृतेऽपि आदित्ये ब्रह्मदृष्टिर्वा ब्रह्मणि आदित्यदृष्टिर्वा इत्यत्र नियमः कोऽपि नोपलभ्यते। नियमस्य अनुपलम्भात् स्वेच्छया किमपि कर्तुं शक्यते। उपासकस्य तत्र स्वेच्छा वर्तते इति तत्र प्रथमतः पूर्वपक्षः। अथवा ब्रह्मणि आदित्यदृष्टिः कर्तव्या इति। इदानीं ब्रह्मणि आदित्यादीनां दृष्टिः यदि आरोप्यते तर्हि मुख्यत्वं ब्रह्मणः आगच्छति। पूर्वमेव अस्माभिः चिन्तितं खलु, आदित्यादिदृष्टिभिः ब्रह्मणः उपासनम् इति। उपासनायां ब्रह्मणः मुख्यत्वम् उपास्यत्वम् आगच्छति। अतः एवमेव कर्तव्यम् इति पूर्वपक्षः। तदेव पश्यतु। अथवा प्रथमतः पश्यतु, तत्र अनियमः नियमकारिणः शास्त्रस्य अभावादित्येवं प्राप्तम्, अथवा आदित्यादिदृष्टयः एव ब्रह्मणि कर्तव्याः इत्येवं प्राप्तम्। एवं हि आदित्यादिभिः ब्रह्म उपासितं भवति, आदित्यादिदृष्टिभिः ब्रह्म उपासितं भवति, ब्रह्मोपासनं च फलवत् इति शास्त्रमर्यादा। भवतु। ब्रह्मणः उपासनं क्रियते चेत् अस्माकं कः लाभः इत्युक्तौ, आदित्यादिदृष्टिभिः ब्रह्मणः यदि उपासनं तर्हि ब्रह्मैव तत्र उपास्यं भवति इति कृत्वा ब्रह्मोपासनया उत्कृष्टं फलं लभ्यते। तदेव शास्त्रमर्यादा। शास्त्रमपि तथैव वदति। तस्मात् न ब्रह्मदृष्टिः आदित्यादिषु इत्येवं प्राप्ते ब्रूमः। एवं पूर्वपक्षे प्राप्ते तत्र ब्रूमः इति सिद्धान्तः आरभ्यते। अवगतं खलु? अत्र पूर्वपक्षः सम्यक् अवगतः? आचार्य। सिद्धान्तम् एकवारं वदतु महोदय। सिद्धान्ते वा? इदानीं सिद्धान्तः अग्रे आगमिष्यति। हलो। आमाम्, अस्तु अस्तु आचार्य। एकवारं पठित्वा। सिद्धान्तः कोऽपि नास्ति, ब्रह्मदृष्टिरेव आदित्यादिषु कर्तव्या, यतः उत्कृष्टदृष्टिः निकृष्टेषु क्रियते इति अग्रे वदन्ति। लौकिकं नियमम् एकं दर्शयित्वा आचार्याः एव वदन्ति, तत्र स्फुटम् अवगम्यते। इतोपि अग्रे गच्छामश्चेत् भवतु। अस्तु आचार्य। ब्रह्मदृष्टिरेव आदित्यादिषु स्यात् इति सिद्धान्तः। कुतः? कस्मात्? उत्कर्षात् इति। ब्रह्मदृष्टिः उत्कर्षात् इति सूत्रम्। ब्रह्मदृष्टिरेव कर्तव्या आदित्यादिषु। कुतः? उत्कर्षात् इति। एवम् उत्कर्षेण आदित्यादयः दृष्टाः भवन्ति उत्कृष्टदृष्टेः तेषु अध्यासात्, तथा च लौकिको न्यायः अनुगतो भवति। भवतु। अत्र एवं वदन्ति, ब्रह्मणः उत्कर्षात् नाम आदित्यः एवं ब्रह्म, अनयोर्मध्ये कः उत्कृष्टः? ब्रह्मैव उत्कृष्टः, ब्रह्मैव उत्कृष्टः पदार्थः। अतः ब्रह्मणः एव उत्कर्षात् ब्रह्मणः एव दृष्टिः आदित्यादिषु कर्तव्या। कुतः? एवं सति आदित्यादयः उत्कर्षेण दृष्टाः भवन्ति। यदि
उत्कृष्टदृष्टिः आदित्यादिषु क्रियते आदित्यादयः अपि उत्कर्षेण दृष्टाः भवन्ति एवं सति लौकिको न्यायः अपि सङ्गच्छते अनुगतो भवति लौकिकं न्यायम् एकवारं वदामि किमपि नास्ति इदानीं कश्चन सामान्यतः गच्छतु इदानीं कश्चन साधारणः अध्यापकः वर्तते तस्य निकटे गत्वा भो भवान् प्राध्यापकसमानः वर्तते उत्कृष्टम् अध्यापकम् उदाहरणरूपेण दर्शयित्वा भवान् तद्वद् वर्तते इति यदि वदामः तर्हि सः सन्तुष्टो भवति खलु भवान् अध्यापकवदस्ति इत्युक्तौ माम् उत्कर्षेण पश्यति मयि उत्कृष्टदृष्टिं स्थापयति इति सः सन्तुष्टो भवति सन्तुष्टो भूत्वा सम्यक् पाठादिकं वदति भवतु सः अन्यः विचारः यत्र कुत्रापि गच्छतु यदि एकत्र उत्कृष्टदृष्टिः यदि स्थाप्यते यदि क्रियते तर्हि सः सन्तुष्टो भवति इति लोके दृष्टं भृत्यस्य निकटे गत्वा त्वं राजावदस्ति राजावद् भासते त्वं इति यदि वदामः तर्हि सः भृत्यः सम्यक् सन्तुष्टो भूत्वा अन्तः राज्ञः निकटे प्रेषयति सः सन्तुष्टो भूत्वा यदि वैपरीत्येन पश्यामः राज्ञः निकटे गत्वा भो राजा त्वं भृत्यवद् भासि इति यदि वदामः तर्हि किं भवति शिरश्छेदनं भवति तथा सः शिक्षां ददाति खलु उत्कृष्टस्य निकटे गत्वा तस्मिन् उत्कृष्टे निकृष्टदृष्टिः यदि क्रियते तर्हि सः निकृष्टदृष्ट्या अध्यारोपितः सन् निकृष्टो भवति तदा अस्माकं दुष्फलम् आगच्छति लोके अयं न्यायः दृष्टः प्राध्यापकस्य निकटे गत्वा भवान् साधारण अध्यापकवद् भासि इत्युक्तौ माम् अयं न्यूनभावेन न्यूनदृष्ट्या पश्यति इति कृत्वा सः कुपितो भवति खलु एवं रीत्या दृश्यते अतः उत्कृष्टः यः वर्तते उत्कृष्टस्य दृष्टिः निकृष्टे यदि क्रियते तर्हि सः निकृष्टः सन्तुष्टो भवति अस्माकं वरं ददाति इति लोकमर्यादा तादृशलोकमर्यादया इदानीम् आदित्यादिषु यदि उत्कृष्टस्य ब्रह्मणः दृष्टिः क्रियते तर्हि आदित्यादयः सन्तुष्टाः भवन्ति सन्तुष्टाः भूत्वा फलं यच्छन्ति यदि वैपरीत्येन अत्र ब्रह्म सन्तुष्टो न भवति इत्यादिकं न वक्तव्यं किन्तु लोकविरोधः आगच्छति इत्येव नाम उत्कृष्टे ब्रह्मणि निकृष्ट आदित्यादीनां दृष्टिः यदि क्रियते निकृष्टः इत्युक्तौ ब्रह्मापेक्षया निकृष्टः इति अस्मदपेक्षया उत्कृष्टः एव आदित्यः तथापि ब्रह्मापेक्षया निकृष्टः इति कृत्वा उत्कृष्टे ब्रह्मणि निकृष्टस्य आदित्यस्य दृष्टिः यदि क्रियते तर्हि लोकविरुद्धता एव आगच्छति अतः लोकविरुद्धतया तथा न कर्तव्यं लोकविरुद्धन्यायानुगुण्येन ब्रह्मदृष्टिरेव आदित्यादिषु कर्तव्या इति अयं सिद्धान्तः अवगतः खलु अभिप्रायः सिद्धान्ताभिप्रायः इदानीम् अग्रे गच्छामः यदि सिद्धान्ताभिप्रायः अवगतः तद् आचार्यः अपि अमुमेव अर्थं वदति तथा च लौकिकः न्यायः अनुगतो भवति उत्कृष्टदृष्टिर्हि निकृष्टे अध्यसितव्या इति लौकिकः न्यायः यथा राजदृष्टिः क्षत्तरि क्षत्ता इत्युक्तौ कश्चन भृत्यः अथवा कश्चन अन्यत्र वर्तते खलु कश्चन न्यूनः कश्चन यथा राजदृष्टिः क्षत्तरि स च अनुसर्तव्यः विपर्यये प्रत्यवायप्रसङ्गात् नाम लोके यः न्यायः क्रियते स एव न्यायः अत्रापि अनुसर्तव्यः विपर्यये प्रत्यवायप्रसङ्गात् न हि क्षत्रुदृष्टिपरिगृहीतः राजा निष्कर्षं नीयमानः श्रेयसे स्यात् नाम लोके प्रत्यवायः भवति वेदे भवति वा न वा इति अन्यत्र अनन्तरं विचारः लोके प्रत्यवायः भवति नाम क्लेशः आगच्छति कीदृशः क्लेशः क्षत्रुदृष्टिपरिगृहीतः राजा निकर्षं नीयमानः श्रेयसे तु न भवति श्रेयसे न भवति सः शिक्षां यच्छति
एवमेव वेदेपि स्यात् लोकविरुद्धतया। ननु शास्त्रप्रामाण्यात् अनाशङ्कनीयः अत्र प्रत्यवायप्रसङ्गः न च लौकिकन्यायेन शास्त्रीया दृष्टिः नियन्तुं युक्ता अत्र उच्यते। भवतु। एवञ्च अत्र एतावत्पर्यन्तं किमुक्तं? लोकदृष्ट्यानुगुण्येन ब्रह्म उत्कृष्टस्य ब्रह्मणः एव दृष्टिः निकृष्टेषु आदित्यादिषु कर्तव्या। भवतु अत्र मध्ये कश्चन आगत्य पृच्छति, इदानीं लौकिकनियमानुसारेण वैदिकनियमानां पालनं, वैदिकवाक्यपालनं कथं कर्तुं शक्यते? लोके तथा स्यात्। शास्त्रप्रामाण्यमादाय शास्त्रे यथा वर्तते तत् तथैव कर्तव्यं। लोकन्यायानुगुण्येन शास्त्रार्थ परिवर्तनं तु न कर्तव्यं खलु। तथा लौकिकेन न्यायेन शास्त्रीया दृष्टिः कथं नियन्तुं शक्यते? सा न युक्ता खलु इति चेत् अत्रोच्यते। अत्र इतोपि निर्धारणं क्रियते। निर्धारिते शास्त्रार्थे एतदेवं स्यात्, संदिग्धे तु तस्मिन् तन्निर्णयं प्रति लौकिकोऽपि न्यायः आश्रीयमाणः न विरुध्यते। सम्यक्। नाम शास्त्रार्थः यत्र निर्णीतः, नाम अस्य वाक्यस्य अयमेव अर्थः इति यत्र शास्त्रार्थः निर्णीतः, तत्र लोकन्यायानुसारेण अर्थविपर्ययः न कर्तव्यः। यथा नेहना नास्ति किञ्चन इत्यादि वाक्यैः लौकिकपदार्थानां मिथ्यात्वम् अवगतम्। एतादृश मिथ्यात्वनिश्चयानन्तरं लौकिकं प्रत्यक्षं दृष्ट्वा लौकिकप्रत्यक्षानुगुण्येन सन्घटः इति प्रत्यक्षानुगुण्येन अर्थविपर्ययः न कर्तव्यः। तत्र मिथ्यात्वश्रुतौ अर्थविपर्ययः न कर्तव्यः। यतः तत्र मिथ्यात्वनिर्णयः जातः। यत्र तु अर्थनिर्णयः न जातः तत्र तु लौकिकन्यायानुसारः वर्तते एव। वेदे बहुत्र पूर्वमीमांसायाम् उत्तरमीमांसायां बहुत्र लौकिकन्यायानुगुण्येन संदिग्धः शास्त्रार्थः निर्धार्यते इति दृष्टमेव। किञ्च प्रकृतेपि कस्य नाम कुत्र कस्य दृष्टिः कर्तव्या इति सन्देहो वर्तते इति कृत्वा लौकिकन्यायानुसारेण अत्र निर्णयः क्रियते। तत्र क्लेशः कोऽपि नास्ति। अतः संदिग्धे तु तस्मिन् निर्णयं प्रति लौकिकोऽपि न्यायः आश्रीयमाणः न विरुध्यते। तेन च उत्कृष्टदृष्ट्यध्यासे शास्त्रार्थे अवधार्यमाणे निकृष्टदृष्टिम् अध्यस्यन् प्रत्यवेयात् इति श्लिष्यते। एवं वदन्ति। एवञ्च प्रकृते सन्देहः वर्तते। तत्र लौकिकन्यायानुसारेण संदिग्धः अर्थः निर्धारितः। अर्थे तु निर्धारिते तत्र निकृष्टे उत्कृष्टदृष्टिः कर्तव्या इति शास्त्रार्थः निर्णीतः। निर्णयानन्तरं यदि विपर्ययं करोति, नाम निकृष्टे उत्कृष्टदृष्टिं करोति, उत्कृष्टे निकृष्टदृष्टिं यदि करोति विपर्ययेण, तदा तु प्रत्यवायः भवत्येव। तदेव। तेन च उत्कृष्टदृष्ट्यध्यासे शास्त्रार्थे अवधार्यमाणे निकृष्टदृष्टिम् अध्यस्यन् प्रत्यवेयात् इति श्लिष्यते। श्लिष्यते इत्युक्तौ इति युक्तम्, युज्यते इति। प्राथम्याच्च आदित्यादिशब्दानां मुख्यार्थत्वम् अविरोधात् ग्रहीतव्यम्। किञ्च सिद्धान्तलेशसङ्ग्रहः पठितः खलु भवद्भिः? सञ्जातं वा इतः पूर्वं? किम् चलति महोदय? इदानीं तत्र सिद्धान्तलेशसङ्ग्रहे एकः न्यायः आगतः। उपक्रमाधिकरणन्यायः इति। उपक्रमाधिकरणन्यायः कः इत्युक्तौ उपक्रमे यः अर्थः श्रूयते सः असन्दिग्धः वर्तते। अनन्तरं यः अर्थः श्रूयते स तु पूर्वापेक्षया विरुद्धत्वात् सन्दिग्धः इति सः न्यायः। नाम एकस्मिन्नेव वाक्ये अथवा एकस्मिन् प्रकरणे पूर्वम् एकः अर्थः उक्तः, तदनन्तरं तद्विरुद्धः अर्थः उच्यते यदि, तर्हि पूर्वोक्तः अर्थः एव ग्राह्यः असन्दिग्धत्वात्। द्वितीयः यः अर्थः श्रूयते तस्य तु अर्थान्तर ग्रहणं कर्तव्यं। तत्र पदस्य अर्थान्तरग्रहणं कर्तव्यं, लक्षणा स्वीकर्तव्या इति उपक्रमाधिकरणन्यायः। प्रकृतेपि तत् पश्यतु।
आदित्यो ब्रह्मा इति वर्तते। आदित्यो ब्रह्मा इत्यत्र यदि आदित्ये ब्रह्मदृष्टिः इति अर्थः, नाम आदित्यः ब्रह्मदृष्ट्या उपासितव्यः इति वाक्यार्थः वक्तव्यः, अथवा आदित्यदृष्ट्या ब्रह्म उपासितव्यम् इति खलु। तत्र वाक्यं कथं वर्तते इति पश्यताम्। आदित्यो ब्रह्मेत्यादेशः, आदित्यः ब्रह्म इति आदेशः इति वर्तते। आदित्यः ब्रह्मा इति आदेशः तत्र प्रथमैव विभक्तिर्वर्तते, तत्र अर्थान्तरं तत्र स्वारसिकः अर्थः वक्तुं न शक्यते प्रथमा विभक्तिः, यतः प्रातिपदिकार्थमात्रपरत्वं खलु प्रथमा विभक्तेः। अतः किं वक्तव्यम्? आदित्यः ब्रह्मदृष्ट्या उपासनीयः इति वा, अथवा आदिश्यते एवं उपासनीयः इति वा, आदित्यदृष्ट्या ब्रह्म उपासनीयम् इति वा वक्तव्यम्। नाम एकस्य पदस्य मुख्यार्थत्वम् अपरस्य पदस्य दृष्टिपरत्वं वक्तव्यम्। अवगतम्? नाम ब्रह्मपदस्य ब्रह्मदृष्टिः इति अर्थः वक्तव्यः, अथवा आदित्यपदस्य आदित्यदृष्टिः इति अर्थः वक्तव्यः। उभयोर्मध्ये कस्य पदस्य लक्षणा युक्ता इति यदि आलोचना, आदित्यो ब्रह्मा इत्यत्र आदित्यशब्दः प्रथमतः श्रुतः, प्रथमतः श्रुतत्वात् तस्य मुख्यार्थपरत्वं नाम आदित्यः इत्येव अर्थः। तदनन्तरं ब्रह्मशब्दः श्रुतः। इदानीं प्रथमाविभक्त्यनन्तरं पुनः प्रथमाविभक्तिपरं पदं यदि श्रूयते तर्हि नीलमुत्पलम् इतिवत् न सङ्गच्छते। तर्हि कथं वक्तव्यम् इत्युक्तौ तत्र एतादृशदृष्टिपरत्वम् इत्येव वक्तव्यं। तर्हि ब्रह्मपदस्य ब्रह्मदृष्टिपरत्वम् उच्यते। आदित्यशब्दस्य मुख्यार्थपरत्वम् आदित्यपरत्वमेव। ब्रह्मपदस्य अनन्तरं श्रूयमाणस्य ब्रह्मदृष्टिपरत्वम् उच्यते। एवञ्च आदित्यः ब्रह्मदृष्ट्या उपासनीयः इति अर्थः फलति। यदि आदित्यशब्दस्य आदित्यदृष्ट्या ब्रह्म उपासनीयम् इति अर्थं यदि वदामः तर्हि उपक्रमाधिकरणन्यायविरोधः आगच्छति। अयं विचारः अवगतो वा? क्वचित् कश्चन अत्र इदं वर्तते, अवगतं वा? अयं विचारः अवगतो वा? आचार्य भवतु, स्पष्टता वर्तते चेत् अग्रे गच्छामः। एवञ्च उपक्रमाधिकरणन्यायानुसारेण प्राथम्यात् आदित्यशब्दस्य मुख्यार्थपरत्वं, ब्रह्मशब्दस्य तदनन्तरत्वाच्च नाम सन्दिग्धत्वात् अत्र ब्रह्मदृष्टिपरत्वं वक्तव्यम्। एवञ्च आदित्यः ब्रह्मदृष्ट्या उपासनीयः इत्यर्थः वक्तव्यः। तदेव अत्र अस्ति भाष्ये, पश्यतु। प्राथम्याच्च आदित्यादिशब्दानां मुख्यार्थत्वम् अविरोधात् ग्रहीतव्यम्। अविरोधाधिकरणन्यायेन इत्यभिप्रायः। तैः स्वार्थवृत्तिभिः अविरुद्धायां बुद्धौ पश्चात् अवतरतः ब्रह्मशब्दस्य मुख्यया वृत्त्या सामानाधिकरण्य असम्भवात् ब्रह्मदृष्टिविधानार्थतैव अवतिष्ठते। भवतु। एवञ्च प्रथमतः आदित्यशब्दस्य मुख्यार्थपरत्वं बुद्धौ सञ्जातम् अविरुद्धत्वादेव। तदनन्तरं ब्रह्मशब्दः तद्विरुद्धतया श्रूयमाणः दृष्टिपरत्वे एव अवकल्पते इति अनुपपत्तिप्रतिसन्धानेन तत्र दृष्टिविधानम् इत्येव पर्यवस्यति। भवतु। एवं रीत्या तत्र निर्णयः क्रियते। एवञ्च अत्र एतावत्पर्यन्तं कारणद्वयम् उक्तं। किमिति? प्रथमतः उत्कर्षादिति, नाम आदित्ये ब्रह्मदृष्टिः कर्तव्या। कुतः? ब्रह्मणः उत्कर्षात् इति प्रथमा युक्तिः। द्वितीया युक्तिर्वर्तते प्राथम्यादिति। आदित्यशब्दः प्रथमतः श्रुतः, अतः तस्य मुख्यार्थपरत्वं ब्रह्मशब्दस्य ब्रह्मदृष्टिपरत्वम् इति तत्र अविरोधाधिकरणन्यायमादाय उपक्रमाधिकरणन्याय
न्यायमादाय तत्र एवं विचारः कृतः। तृतीया युक्तिर्वर्तते इति शब्दशिरस्कत्वात् इति। नाम यत्र इति शब्दः श्रूयते तस्य दृष्टिः इतिवत् भवति। यथा पश्यामः, अयं बालकः सिंह अयं बालकः सिंह इति ग्राह्यः इति यदि वदामः तर्हि अयं न सिंहः किन्तु सिंहदृष्टिः कर्तव्या इति खलु। अस्मिन् बालके सिंहदृष्टिः कर्तव्या। यत्र दृष्टिविधानम् अपेक्षते तत्र इति शब्दशिरस्कत्वम् अस्ति भवति। लोके तथैव भवति। अयं इदानीं प्राध्यापकाः अन्यत्र गच्छन्ति, अतः एनमेव प्राध्यापकः इति गृह्णीयात् इति शब्दं यदि स्थापयामः तर्हि तद् दृष्टिविधानं भवति खलु। नाम यस्य पदस्य इति शब्दशिरस्कत्वं तद्दृष्टिविधानम् इति तु लोके ज्ञायते। एवं प्रकृते अपि आदित्यः ब्रह्मेति इति ब्रह्मशब्दस्यैव इति शब्दशिरस्कत्वं वर्तते। अतः ब्रह्मदृष्टिविधानम् इति ज्ञातुं शक्यते इति तृतीया युक्तिः। ब्रह्मदृष्टेरेव विधानं न तु आदित्यदृष्टिः इत्यत्र तृतीया युक्तिः अवतिष्ठते। इति परत्वादपि ब्रह्मशब्दस्य एषः अर्थः न्यायः। तथा हि ब्रह्मेत्यादेशः ब्रह्मेत्युपासीत ब्रह्मेत्युपास्ते इति च सर्वत्र इति परं ब्रह्मशब्दम् उच्चारयति उच्चारयति शब्दांस्तु आदित्यादिशब्दान्। अवगतं खलु। तत्र आदित्यादिशब्दानाम् इति शब्दशिरस्कत्वं नास्ति, ब्रह्मशब्दस्य तु इति शब्दशिरस्कत्वं वर्तते। अतः ब्रह्मदृष्टिरेव अत्र विधित्सिता इति ज्ञातव्यम्। ततश्च यथा शुक्तिकां रजतमिति प्रत्येति इत्यत्र शुक्तिवचनः एव शुक्तिका शब्दः, रजतशब्दस्तु रजतप्रतीतिलक्षणार्थः। इदम् उदाहरणं सम्यक् अस्ति। वदतु। शुक्तिकां रजतमिति प्रत्येति। तत्र शुक्तिकाम् इत्यत्र मुख्यार्थः शुक्तिकार्थः स्वीक्रियते। रजतमिति इत्यत्र इति शब्दः रजतशब्देन सह वर्तते। रजतशब्दस्यैव इति शब्दशिरस्कत्वं वर्तते। अतः तत्र रजतदृष्टिपरत्वं शुक्तिकां रजतवत् पश्यति, तत्र दृष्टिः रजतप्रतीतिलक्षणा तत्र क्रियते। अवगतम्। एवञ्च तथा हि ततश्च यथा शुक्तिकां रजतमिति प्रत्येति इत्यत्र शुक्तिवचनः शुक्तिका शब्दः, रजतशब्दस्तु रजतप्रतीतिलक्षणार्थः। प्रत्येत्येव हि केवलं रजतमिति न तु तत्र रजतमस्ति खलु। तत्र शुक्तिकां रजतमिति जानाति इत्युक्तौ तत्र रजतं नास्ति, शुक्तिका रजतं न भवति, किन्तु रजतभ्रममात्रं वर्तते इति तु सर्वे जानन्ति एव। एवञ्च तत्र भ्रमपरत्वमात्रं। प्रकृते तु दृष्टिः उपासनारूपा दृष्टिः अत्र विधित्सिता इति ज्ञातम्। एवम् अत्रापि आदित्यादीन् ब्रह्म इति प्रत्येति इति गम्यते। वाक्यशेषोऽपि च द्वितीया निर्देशेन आदित्यादीनेव उपास्तिक्रियायाः व्याप्यमानान् दर्शयति। भवतु। इदानीम् अपरा युक्तिः वर्तते वाक्यशेषः। वाक्यशेषे आदित्यादीनां द्वितीया विभक्तिः श्रूयते। इदानीम् उपासनं क्रियते इति वदतु। कस्य उपासनं नाम किं विषयकम् उपासनम् इति विषयजिज्ञासा भवति। विषयजिज्ञासायां तत्र किं वक्तव्यम्? आदित्यमुपास्ते। उपास्ते इत्युक्तौ कम् उपास्ते? आदित्यमुपास्ते खलु। एवं वक्तव्यम्। इदानीम् उपास्याकाङ्क्षायां द्वितीया विभक्त्या निर्दिष्टं यद्वर्तते तस्यैव उपास्यत्वेन अन्वयः भवति। आदित्यम् उपास्ते, राजानम् उपास्ते, गुरुम् उपास्ते इत्यत्र द्वितीया विभक्ति निर्दिष्टस्यैव उपास्यत्वेन अन्वयः दृश्यते लोके खलु, लौकिकवाक्येषु।
एवं प्रकृतेऽपि वाक्यशेषे आदित्यादीनां द्वितीया विभक्त्या निर्देशो वर्तते। पश्यतु, वाक्यशेषोऽपि च द्वितीया निर्देशेन आदित्यादीनेव उपास्तिक्रियायाः व्याप्यमानान् दर्शयति। व्याप्यम् इत्युक्तौ विषयः, व्याप्यं विषयम् इत्यनयोः भेदो नास्ति। ज्ञानव्याप्यम् इत्युक्तौ ज्ञानविषयः इति अर्थः। एवञ्च उपास्तिक्रिया व्याप्यम् इत्युक्तौ उपास्तिक्रियायाः विषयः इति। उपास्तिक्रियायां कः विषयः, किं विषयकम् उपासनम् इत्युक्तौ आदित्यादीनामेव तत्र उपास्यत्वम्, उपासना क्रियाकर्मत्वम्। कुतः? द्वितीया विभक्त्या निर्देशात्। पश्यतु, स य एतमेवं विद्वान् आदित्यं ब्रह्मेत्युपास्ते, यो वाचं ब्रह्मेत्युपास्ते, यः संकल्पं ब्रह्मेत्युपास्ते इति च। तत्र पश्यतु, आदित्यं ब्रह्मेत्युपास्ते इति आदित्यम् इति द्वितीया निर्देशः। एवमेव वाचं ब्रह्मेत्युपास्ते, तद्वत् संकल्पं ब्रह्मेत्युपास्ते इति सर्वत्र द्वितीया निर्देशात् संकल्पादीनां, नाम आदित्यादीनां संकल्पादीनामेव तत्र उपास्यत्वम् अवगम्यते। तत्र ब्रह्मणः दृष्टिमात्रं विधीयते। यत् उक्तं ब्रह्मोपासनमेव अत्र आदरणीयं फलवत्वाय इति तदयुक्तम्। उक्तेन न्यायेन आदित्यादीनामेव उपास्यत्वावगमनात्। भवतु पूर्वं एतावत्पर्यन्तं किं कृतं? सिद्धान्तस्थापनं युक्तिभिः कृतम्। अधिकरणेषु इदमपि द्रष्टव्यं, पूर्वपक्षानन्तरं सिद्धान्तस्य स्थापनं क्रियते खलु। सिद्धान्तस्थापनानन्तरं पूर्वपक्षयुक्तिखण्डनमपि कर्तव्यम्, अन्यथा पुनः सन्देहे पर्यवस्यति। इदानीं सिद्धान्तेपि युक्तयः सन्ति, पूर्वपक्षेपि युक्तयः सन्ति चेत् सन्देहे एव पर्यवसामि। अतः सिद्धान्तयुक्तयः समीचीनाः, पूर्वपक्षयुक्तयः खण्डनीयाः इति तु वक्तव्यम्। एवञ्च तत्र पश्यतु, यदुक्तं ब्रह्मोपासनायामेव फलवत्वम्, उत्कृष्टं फलं लभ्यते इति यदुक्तं, तदत्र उपास्यनिर्णये नावतरति। यतः उक्त हेतुचतुष्टयम् उक्तं खलु। उत्कर्षादिति एका युक्तिः, द्वितीया युक्तिस्तु प्राथम्यादिति, आदित्यादीनां प्राथम्यादिति, तृतीया युक्तिस्तु इति शब्दशिरस्कत्वात् ब्रह्मशब्दस्य, चतुर्थी युक्तिस्तु वाक्यशेषे आदित्यादीनां द्वितीया निर्देशात् उपास्यत्वम् अवगम्यते इति। एतादृश युक्तिचतुष्टयेन आदित्यादीनामेव उपास्यत्वम् अवगम्यते। अतः तत्र उत्कृष्टं फलं भवति इति फललोभमात्रेण, केवल फललोभेन तत्र ब्रह्मणः उपास्यत्वं न वक्तव्यं। तत्र वाक्यमर्यादया ब्रह्मणः एव ब्रह्मदृष्टेः अध्यासः आदित्यादीनाम् उपासनम् इत्येव वक्तव्यम्। आदित्यादीनां प्रतीकभूतानाम् उपासनम् इत्येव वक्तव्यम्। भवतु, फलविषये यदुक्तं, फलं तु अतिथ्याद्युपासने इव आदित्याद्युपासनेऽपि ब्रह्मैव दास्यति सर्वाध्यक्षत्वात्। इदानीं सत्यम्, इदानीं कश्चन अतिथिः गृहे आगच्छति। इदानीम् अयम् अतिथिस्तु साक्षात् ब्रह्म नास्ति, अयं मनुष्यः। मनुष्यम् अतिथिं यदि सत्करोति, उपास्ते, तर्हि तत्र फलं भवति वा न वा? अवश्यं फलं भवति। तत्रापि ब्रह्मैव फलं दास्यति। कुतः? सोऽपि मनुष्यः ब्रह्मैव, वस्तुतः ब्रह्मैव खलु। अतः साक्षात् ब्रह्मरूप, साक्षात् यद्यपि ब्रह्मदृष्ट्या तत्र अतिथिमर्यादादिकं न क्रियते, मनुष्यदृष्ट्या एव अतिथिमर्यादादिकं क्रियते, तथापि तत्र ब्रह्मफलं दास्यति चेत् आदित्यादीनामेव उपासनं क्रियते, किन्तु ब्रह्मदृष्ट्या क्रियते चेत् ब्रह्म कुतः न फलं दास्यति? अवश्यं दास्यति। मनुष्यदृष्ट्या अतिथि उपासनं क्रियते चेदेव यदि फलं लभ्यते, तर्हि आदित्यादीनां ब्रह्मदृष्ट्या यदि उपासनं, तर्हि अवश्यं फलं भवत्येव। ब्रह्मैव दास्यति तत्र फलं सर्वाध्यक्षत्वात् ब्रह्मणः। वर्णितं चैतत् फलमत उपपत्तेः तृतीयाध्याये द्वितीय पादे तत्र अयं विचारः आगतः। कुतः फलं,
अपूर्वात् फलम् आगच्छति वा इत्यादि विचारावसरे फलमत उपपत्तेः इत्यादि सूत्रेण अतः ब्रह्मणः एव फलम् आगच्छति। तत्र किञ्चित् अपूर्वस्य खण्डनमेव आगच्छति, किन्तु सम्पूर्णतया अपूर्वस्य खण्डनं नास्ति, किन्तु अपूर्वस्य स्वातन्त्र्यं नास्ति इति। यथा मीमांसकाः कर्मणः प्राधान्यं वदन्ति, अपूर्वस्यैव प्राधान्यं, तथा अपूर्वस्य प्राधान्यं नास्ति, ब्रह्मणः एव फलदातृत्वे प्राधान्यं। स्वामिभृत्य न्यायस्थले स्वामिनः यथा फलदातृत्वं तद्वत् ब्रह्मणः एव फलदातृत्वम् इति तत्र फलमत उपपत्तेः इत्यत्र निर्णीतं खलु। तन्न्यायेनैव प्रकृतेऽपि ब्रह्मदृष्ट्या आदित्यादीनामेव यद्यपि उपासनं तथापि ब्रह्मैव सर्वाध्यक्षत्वात् फलं दास्यति इति उक्तम्। ईदृशं च अत्र ब्रह्मणः उपास्यत्वं यत् प्रतीकेषु तदृष्ट्यध्यारोपणं प्रतिमादिष्विव विष्णुआदीनाम्। एवञ्च सर्वथा अत्र ब्रह्मोपासनं नास्ति एव वा, आदित्यादीनामेव उपासनं वा इत्युक्तौ तथा नास्ति। आदित्यादीनाम् अत्र मुख्यत्वं, यतः प्रतीकोपासनेषु प्रतीकस्यैव मुख्यत्वम् आगच्छति, तथा प्रतीकभूतानाम् आदित्यादीनां मुख्यत्वं ब्रह्मणः तत्र दृष्टिः क्रियते खलु, एवञ्च दृष्टिरूपेण दृष्टिद्वारा ब्रह्मणः अपि उपासनम् अत्र फलति। यथा सालग्राममेव नाम सालग्रामस्यैव अर्चनादिकं करोति, किन्तु विष्णुदृष्ट्या करोति इति कृत्वा परम्परया विष्णुआराधनमेव कृतं यथा भवति, तद्वत् यद्यपि आदित्यादीनेव उपास्ते तथापि परम्परया ब्रह्मोपासनमपि इति फलति। तत्र परम्परया साक्षात् ब्रह्मोपासनं न भवति, प्रतीकोपासनेषु प्रतीकस्यैव मुख्यत्वं, प्रतीकस्यैव उपास्यत्वं, परम्परया ब्रह्मणः तत्र उपास्यत्वम् आगच्छति इति अत्र अधिकरणस्य एवं समाप्तिः भवति। तदनन्तरं दीर्घम् अधिकरणं वर्तते, आदित्यादिमतैश्चाङ्ग उपपत्तिः। भवतु, अत्र इतोपि 5 निमेषाः एव सन्ति, यदि प्रश्नाः सन्ति पृच्छन्तु। नाम अद्यतनपाठे अथवा पूर्वतनपाठेषु वा अथवा कुत्रचित् ब्रह्मसूत्रेषु सन्देहः वर्तते चेत्, अन्यत्रापि कुत्रचित् सन्देहः वर्तते चेत् पृच्छतु, चिन्ता नास्ति। नास्ति आचार्य। भवतु, सम्यक्। तर्हि अत्र स्थापयामः, पुनः सोमवासरे मिलामः। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।